प्रश्नाः सन्ति, जिज्ञासा वर्तते तर्हि रामचन्द्राचार्याणां नम्बर् सर्वेषां सविधे वर्तते। तैः सह मेसेज् द्वारा वा फोन् द्वारा वा प्रत्यक्षं वा भाषितुं शक्नुवन्ति। सम्प्रति Recording stopped. Recording in progress. सम्प्रति प्रोफेसर् रङ्गन् महोदयाः अस्माकं पुरस्तात् वर्तन्ते। तेभ्यः अहं समग्र गुरुकुल परिवार पक्षतः हार्दं स्वागतं व्याहरामि। प्रोफेसर् रङ्गन् महोदयाः स्वयं गृहमेव केन्द्रीकृत्य गुरुकुलं चालयन्ति। बेंगळूरु नगरात् नातिदूरे निसर्ग लेಔಟ್ मध्ये तेषां गृहमेव केन्द्रीकृत्य ते गुरुकुलं चालयन्ति, यत्र वेदाध्ययनं तत्पूरकतया शास्त्राध्ययनं सर्वं प्रचलति पारम्परिकक्रमेण। ते नैकेषु शास्त्रेषु कृतपरिश्रमाः वर्तन्ते। स्नातकोत्तरस्तरं समाप्य यस्व्यास विश्वविद्यालये तैः विद्यावारिधिः उपाधिः प्राप्तः वर्तते। विशिष्य रामायण विषये तेषां अनितरसाधारणी विद्वत्ता वर्तते। रामायणस्य विषये अधिकृतं सर्वदृष्ट्या वक्तुं विद्यमानेषु अंगुलिगणनीयेषु रङ्गन् महोदयाः अपि अन्यतमाः वर्तन्ते इत्यहं साभिमानं सविश्वासं वक्तुं शक्नोमि। विशिष्य अनेके ग्रन्थाः तैः आरचिताः वर्तन्ते। सद्यः काले तैः दशमण्डलात्मक ऋग्वेदमाश्रित्य तस्य आध्यात्मिक व्याख्यानं कथं भवितुमर्हति इति भाष्यमपि तैः लिखितं वर्तते। ते परम्परया एव विशिष्य प्रवचनादिषु तेषां परम्परा वर्तते। कुलपरम्परायामेव तथा ते वर्धिताः, अतः प्रवचनदृष्ट्यापि तेषां नैपुण्यं वर्तते। नैके प्रबन्धाः तेषाम् उपस्थापिताः। एवमेव ते प्रशान्तिकुटीरस्य योगा एंड कॉन्शियसनेस विभागे, योगा अध्यात्म विभागे ते उपप्रमुखाः भूत्वा सर्वान् बोधयन्तः सन्ति। गुरुकुलस्य क्रियाकलापेषु सक्रियाः वर्तन्ते। ते अद्य प्रसिद्धं वाक्यं यत् वर्तते, इतिहासपुराणाभ्यां वेदं समुपब्रह्मये इति, तं विषयं प्राधान्येन केन्द्रीकृत्य स्वकीयं चिन्तनम् उपस्थापयन्ति। अहं पुनः तेभ्यः गुरुकुल परिवारपक्षतः हार्दं स्वागतं व्याहृत्य अनुवर्तयन्तु अवधिम् इति निवेदयामि। आरभामः। वेदमनुच्याचार्योऽन्ते वासिनमनुषास्ति। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः। आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः। सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि। यान्यस्माकगुं सुचरितानि तानि त्वयोपास्यानि
नो इतराणि एके चास्मच्छ्रेया गुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलुक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलुक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् ॐ तैत्तिरीय यजुषाम् अन्तिमे भागे वेदस्य सारभूतमिदं प्रकरणम् आचार्यः गुरुकुले शिष्यं संपूर्णतया अध्यापयित्वा समावर्तनसमये शिष्यस्य अनुशासनं करोति। वेदम् अनुच्य आचार्यः अन्तेवासिनम् अनुशास्ति। तत्र मानवधर्मान् उपदिशति आचार्यः। सत्यं वद धर्मं चर इति आरभ्यते। प्रधानधर्मोऽयं सत्यम् इति श्रीमद् रामायणं वदति। रामायणे श्रीरामचन्द्रः सत्यार्थमेव सर्वं राज्यं तत्याज वनवासम् अकरोत्। तत्र यदा भरतः आगत्य राज्यस्वीकारार्थं रामं प्रार्थयति तदा रामचन्द्रः वदति भरतं प्रति, लक्ष्मीश्चन्द्रादपेयाद्वा हिमवान् वा हिमं त्यजेत् अतीयात् सागरो वेळां न प्रतिज्ञाम् अहं पितुः। चन्द्रः स्वशोभाम् अथवा शैत्यं त्यजेत्, सागरः अपि वेळाम् अतीयात्, हिमवान् अपि हिमान् त्यक्तुमर्हति, किन्तु अहं प्रतिज्ञां कदापि न त्यक्ष्यामि। कस्य प्रतिज्ञां न त्यजति रामचन्द्रः? इयं प्रतिज्ञा स्वप्रतिज्ञा न भवति, स्वपितुः प्रतिज्ञा। पितुः प्रतिज्ञार्थम् एतादृशी श्रद्धा वर्तते पुत्राय चेत् तत्र सत्येन सह पितृभक्तिरपि दर्शिता। न प्रतिज्ञाम् अहं पितुः। सत्यस्य महिमानम् इतोपि वदति श्रीरामचन्द्रः तत्र भरतं प्रति। सत्यमेव ईश्वरो लोके सत्यं पद्माश्रिता सदा सत्यमूलानि सर्वाणि सत्यान्नास्ति परं पदम्। सत्यम् एकाक्षरं ब्रह्म, सत्यमेव ईश्वरः लोके। सर्वेषां देवानाम् उत्तमो देवः सत्यमेव, ईश्वरः सत्यमेव। वयं सर्वे श्रीरामभद्रम् ईश्वररूपेण पश्यामः, आराधयामः, किन्तु स रामः वदति अत्र सत्यमेव मम देवता, सत्यमेव मम ईश्वरः। एवं रामः अस्तीति कारणेनैव सः अस्माकम् ईश्वरः अभवत्। सत्यमेव ईश्वरः लोके सत्यं पद्माश्रिता सदा। महालक्ष्मीः सदा सत्ये एव वसति।
असत्यसन्धं त्यजति महालक्ष्मीः सत्यमूलानि सर्वाणि यानि यानि कर्माणि वयं कुर्मः वैदिकानि वा लौकिकानि वा तान्त्रिकानि वा सर्वेषां कर्मणां साफल्यं सत्यवदनेनैव भवति। यस्मिन् सत्यं नास्ति तस्य वेदाध्ययनमपि व्यर्थमेव। यस्मिन् सत्यं नास्ति तत्र तस्य रामायणपारायणमपि व्यर्थमेव। सर्वाः क्रियाः अपि व्यर्था एव। यथा वयं पश्यामः रावणे वा दुर्योधने वा। रावणः वैदिक एव, पूर्णतया वेदमध्येतवान्। दुर्योधनश्च यस्मिन् गुरुकुले युधिष्ठिरः पपाठ तत्रैव दुर्योधनोऽपि। तस्मादेव वदति जानामि धर्मं न च मे प्रवृत्तिः। एक एव गुरुः दुर्योधन युधिष्ठिरयोः, द्रोणाचार्यः। किन्तु धर्मे प्रवृत्तिः न भवति दुर्योधनस्य इति कारणेन दुर्योधनस्य दुर्योधनत्वं, रावणस्य रावणत्वम्, आचारहीनं न पुनन्ति सन्तः एवम् अस्ति किल। तस्मात् सत्यमूलानि सर्वाणि, अहम् अग्निष्टोमं करोमि, वाजपेयं करोमि, सर्वमस्त्येव, सर्वं साधु एव, किन्तु सर्वेषां कर्मणाम्, अग्निकार्याणां वा लौकिककर्मणामपि सर्वेषाम् आधारभूतम् इदं सत्यम्। सत्यमूलानि सर्वाणि, सत्यात् नास्ति परं पदम्, सत्यात् उत्तमं नास्त्येव इति रामचन्द्रः वदति। श्रीरामः सत्यस्य एतादृशं मुख्यत्वं प्रददाति इति वयं जानीमः। अत्र पश्यामः प्रथमधर्मोऽयं वेदसारभूते प्रकरणे आचार्य अनुशासने सत्यं वद, सत्यं वद इति तत्र आज्ञा अस्ति, अनुशासनमस्ति, विधिवाक्यमस्ति। किन्तु तस्य उदाहरणम् इतिहासे पश्यामः। 25 रामचन्द्रः 25 आरम्भे एव सर्वं राज्यं त्यक्त्वा 14 संवत्सरात्मक वनवासं चचार। किमर्थं? सत्यार्थम् इति एवम् उदाहरणरूपेण धर्मस्य बोधनार्थमेव रामायणे महाभारते तथा पुराणानि प्रवर्तन्ते। इतिहासे पुराणाभ्यां वेदं समुपबृंहयेत्। धर्मं चर। धर्मो नाम कः? तत्र धर्मस्य बहुविवरणानि बहुषु शास्त्रेषु सन्ति। किन्तु मुख्यतया अत्र एकमेव विवरणं गृह्णीमः। लोकक्षेमः धर्मः। मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे। मित्रस्य चक्षुषा समीक्षामहे, मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् इत्यादि श्रुतिवाक्यानि धर्मं निर्दिशन्ति। इंद्र आशाभ्यस्परि सर्वाभ्यो अभयं करत् इत्यादि सर्वत्र सर्वेषाम् अभयं वा क्षेमो वा शान्तिर्वा तदर्थं या भावना अस्ति, तदर्थं यत् कर्म अस्ति, तेषां तदर्थं याः भावनाः सन्ति, यानि कर्माणि सन्ति, तेषां धर्म इति नाम। एवं धर्मं पश्यामः चेत् लोकक्षेमार्थं लोकक्षेमार्थं सदा पाण्डवानां चिन्तनं महाभारते, कृष्णस्य चिन्तनं श्रीमद्रामायणे रामचन्द्रस्य चिन्तनं लोकक्षेमार्थमेव भवति। एतादृशं प्रश्नमेव, एतादृशेन प्रश्नेनैव रामायणस्य आरम्भः भवति। सर्वभूतेषु को हितः? रामायणस्य मध्येपि रामचन्द्रस्य गुणवर्णनसमये कथं जनैः रामस्य व्यवहारः भवति, सम्पर्कः भवति, कीदृशोऽयं रामः राजा भवितुम् अर्हति वा न वा इति दशरथः पृच्छति। स्वजनान् दृष्ट्वा पृच्छति दशरथः।
मम पुत्रस्य अभिषेकं प्रति अहं चिन्तयन् अस्मि, सः आगामी राजा भवितुम् अर्हति वा न वा इति पृच्छति। भवतां चिन्तनम् अत्र अत्यन्तम् आवश्यकं। मम चिन्तनादपि समीचीनतरं भवति, साधुतरं भवति। कारणं तु अन्या मध्यस्थचिन्ता हि विमर्दाभ्यधिकोदया। तस्मात् ब्रुवन्तु रामविषये। तत्समये जनाः वदन्ति, रामः अत्र कुत्रापि न सन्देहः रामस्य विषये। रामः राज्याधिकारी, ज्येष्ठश्रेष्ठश्च। तस्य गुणान् जनाः वदन्ति। तत्र व्यसनेषु मनुष्याणां भृशं भवति दुःखितः, उत्सवेषु च सर्वेषु पितेव परितुष्यति इति जनानां वचनम्। इतोपि समाजे ये वर्णाः विविधाः सन्ति, जातयः सन्ति, तासाम् अथवा तेषां सर्वेषां कृते क्षेमार्थं राम एव प्रवर्तते। तस्मात् रामः राजा भवितुमर्हति। सर्वेषां हि स धर्मात्मा, वर्णानां कुरुते दयां, चतुर्णां हि वयस्थानां, तेन ते तम् अनुव्रताय। एवं सर्वेषां हितविषये चिन्तनं, भावनं, कर्म, तस्यैव धर्म इति नाम। धर्मचरणम् इतिहासपुराणेषु नायकानां मध्ये वयं पश्यामः। धर्मं चर, स्वाध्यायान् मा प्रमदः, स्वाध्याये प्रमादं मा कुरु। गुरुकुलवास अनन्तरं बहूनि कर्माणि भवेयुः। तेषु कर्मसु व्यस्तः सन् वेदस्य विस्मृतिः भवेत्। तस्मात् प्रतिदिनं ब्रह्मयज्ञविषये प्रयत्नं कुर्मः। वेदस्य विस्मृतिः मा भवतु। एका कथा वर्तते। साक्षात् भगवान् वैशम्पायनः, व्यासशिष्यः, ब्रह्मयज्ञसमये किञ्चित् वेदमन्त्रान् विसस्मार। तदर्थं तत्प्रायश्चित्तार्थं बहुसहस्र गायत्री आवृत्तिम् अकरोत् वैशम्पायनः इति। तस्मात् वेदविस्मृतिः पापरूपेण गृहीता। रामायणेऽपि वर्तते। भरतः वदति, यदि अहं रामवनवासस्य कारणं भवामि तर्हि वेदविस्मृत्या यत् पापं प्राप्नोति तत् पापम् अहमपि प्राप्नोमि। उपदिष्टं सुसूक्ष्मार्थं शास्त्रं यत्नेन धीमता स नाशयतु दुष्टात्मा यस्य आर्यः अनुमते गतः इति भरतः अयोध्याकाण्डे वदति। तस्मात् स्वाध्यायात् मा प्रमदः, आचार्याय प्रियं धनमाहृत्य। गुरुदक्षिणा विषये इदं वाक्यम्। गुरुकुले फीस् स्ट्रक्चर् नास्ति। प्रायशः इदानीमपि बहुषु गुरुकुलेषु फीस् स्ट्रक्चर् नास्ति। कारणं तु विद्या, प्रधानतया वेदविद्या, शास्त्रविद्या एका कमाडिटी नास्ति। वाणिज्यरूपेण विद्या न प्रवर्तते। तर्हि गुरुकुलस्य गुरुकुलीयानां योगक्षेमौ कथं भवतः? भिक्षाचर्यं चरन्ति। ब्रह्मचारिणः विद्यार्थिनः भिक्षाचर्यं कृत्वा आनीय आचार्येभ्यः निवेद्य तेपि गृह्णन्ति। एवमेव गुरुकुलस्य योगक्षेमौ प्रवर्तेते। किन्तु अध्ययन अनन्तरम् आचार्यैः अपेक्षिता दक्षिणा दातव्या इति विधिः अस्ति। आचार्याय प्रियं धनमाहृत्य। तच्छास्त्रवचनं मनसि कृत्वा कौत्सो नाम शिष्यः स्व आचार्यं पृष्टवान्। स्कान्दे वर्तते इयं कथा। गुरुदक्षिणा विषये तं दरिद्रं ज्ञात्वा आचार्यः अवोचत्,
तदर्थं मा यत्नं कुरु गच्छ इति पुनः पुनः कौत्सः प्रार्थितवान्। तदा कुपितो भूत्वा आचार्यः अवदत् गच्छ सुवर्णमानय बहुसुवर्णमानय। आचार्येण संख्यापि दत्ता, अहं विस्मृतवान्। एतादृशसुवर्णं बृहत् सुवर्णमानय इति उक्तवान्। तदर्थम् इयं कथा रघुवंशेपि कालिदासस्य रघुवंशेपि वर्तते, प्रधानतया स्कान्दे वर्तते इयं कथा। सः गतवान्, कुत्र गत्वा सुवर्णम् आनेतव्यं भवति। तस्मिन् समये चक्रवर्ती रघुः शशास। अयोध्यायां रघुः वर्तते, तं गत्वा प्रक्ष्यामि इति रघुम् आगत्य रघुं ददर्श सः। किन्तु रघुरेव उटजे अस्ति, सर्वत्यागं कृत्वा लोकहितमेव चरन् एकस्मिन् उटजे मृद्भाण्डेन सहितः अवसत्। तादृशीं दशां दृष्ट्वा रघोः अयं विद्यार्थी, अयं बालकः, सः अस्माकम् अत्र किं कार्यम् इति चिन्तयित्वा गच्छन् अस्ति। रघुः तम् आहूय पृच्छति, अरे किमर्थमत्र आगतवान् इति। सः वदति, गुरुदक्षिणार्थम् आगतवान् इति। एतादृशसुवर्णस्य अपेक्षा अस्ति, गुरुः अपेक्षते। तत्समये रघुः आज्ञां ददाति कुबेरं प्रति। कुबेरं प्रार्थयति सुवर्णवृष्ट्यर्थं। सुवर्णवृष्टिः अभवत् तत्र। सुवर्णं स्वीकुरु इति रघुः अवदत्, किन्तु यादृशं धनम् अपेक्षितम् आचार्येण तादृशमेव तदेव स्वीकृतवान् शिष्यः। अन्यत् सर्वं शिष्येण तत्रैव क्षिप्तम्। आश्चर्यभूता इयं कथा। तादृश विरक्तः अयं शिष्यः। अस्यां कथायाम् अपि गुरुदक्षिणा विषये वयं पश्यामः। अन्या कथा अस्ति भागवते। कृष्णः साक्षात् भगवान् सन्नपि मनुष्य अवतारे गुरुसमीपे गुरुनिकटे मया अध्ययनं कर्तव्यम् इति संकल्प्य सान्दीपनिं गुरुम् आगच्छति, उज्जयिन्यां पठति, गुरुकुलवासं करोति, गुरुगृहवासं करोति। तत्र अध्ययनं कृत्वा आचार्यं दृष्ट्वा पृच्छति, गुरुदक्षिणा का अपेक्षिता इति। आचार्यः अवदत्, अहं मम पत्नीं गुरुमातरं पृष्ट्वा वक्ष्यामि इति। मम कापि अपेक्षा नास्ति। भगवान् कृष्ण एव मम शिष्यः, इतोपि किं वरमपेक्षितम्। किन्तु मातरं प्रक्ष्यामि इति उक्त्वा गुरुमातरम् अपृच्छत्। गुरुमाता तु वात्सल्यभावपूर्णा। 12 संवत्सरपूर्वं मम पुत्रः, अस्माकम् आवयोः पुत्रः मृतः समुद्रे। तस्मात् तं पुत्रम् आनय इति वदतु। अरे कथम् एतत् भवितुमर्हति? कारणं तु आचार्यः अपि जानाति, आचार्यमाता अपि जानाति, कृष्णः सामान्यमनुष्यः नास्ति इति। तज्जानन्नेव आचार्यः कृष्णं प्रति वदति, पुत्रमानय। कृष्णः समुद्रतीरम् आगच्छति। गुर्जरदेशे अस्ति। तत्र रणच्छोडराय मन्दिर इति, तस्मिन् स्थाने एव शङ्खोद्धारक्षेत्रे तत्र भगवान् कृष्णः आगत्य समुद्रं पृच्छति, मम गुरुपुत्रः कुत्र इति। समुद्रराजा आगत्य नमस्कृत्य वदति, अहं न जानामि, अत्र एकः असुरः अस्ति, तस्य नाम पञ्चजन इति। पञ्चजनेन हतः गुरुपुत्रः। तदनन्तरं समुद्रे एव प्रविश्य कृष्णः तेन असुरेण युद्धमकरोत्। तम् असुरं हत्वा तस्य शिरसि
यः शङ्खः अभवत् तं शङ्खम् आनीय यमलोकमेव दत्त्वा तत्र प्रदद्मौ। यमः भीतभीतः सन् कृष्णचरणे पतित्वा अपृच्छत्, स्वागतं, किमर्थं भवान् आगतः इति। कृष्णेन अत्र उच्यते, मम गुरुपुत्रः कुत्र? अत्र भवान् गुरुपुत्रम् आनीतवान्, इदानीं सः अपेक्षितः मत्समीपम् आनय इति कृष्णः अवदत्। यमः अवदत्, साधु एव मया आनीतः सः, कारणं तु तस्य प्रारब्धम् एवमेव भवति। प्रारब्धम् अहमपि जानामि, किन्तु अहम् ईश्वरः आगतः, प्रारब्धमपि परिवर्तयामि। तत्र श्लोकः भागवते, गुरुपुत्रम् इह आनीतं निजकर्म निबन्धनम् आनयस्व महाराजे मच्छासन पुरस्कृतः। मम आज्ञा, तदर्थम् आनये। प्रारब्धादपि श्रेष्ठः ईश्वरसङ्कल्पः इति कारणेन यमः तं पुत्रम् आनीय कृष्णाय दत्तवान्। कृष्णः तं पुत्रम् आनीय सान्दीपनि गुरवे दत्त्वा, इदानीं प्रत्यक्षतया सर्वे पश्यन्ति कृष्णः ईश्वर इति, किन्तु विनीतो भूत्वा मनुष्यवत् साञ्जलिः आचार्यं नमस्कृत्य वदति, मम विद्यायाः विस्मृतिः मा भवतु इति प्रार्थयति। आचार्योऽपि किञ्चित् चिन्तयित्वा, सः जानाति कृष्णः कः इति, किन्तु किञ्चित् चिन्तने निमग्नः। तदनन्तरं नेत्रे उन्मील्य, भगवद्विडम्बनमे इदं विडम्बनमेव अहमपि अनुसरामि, एतद् विडम्बनमेव भगवतः कृष्णस्य इच्छा चेत्, सङ्कल्पः चेत् अहमपि तद् अनुसरामि इति चिन्तयित्वा, इति विचार्य तदनन्तरम् आचार्यः आशींषि प्रददौ। अवतारपुरुषोऽपि भगवान् कृष्णः गुरुकुले वासमकरोत्, गुरुदक्षिणामपि समर्पितवान्, गुरोः आशीर्वादम् अपेक्षते इति एतत् सर्वं वयं पश्यामः। आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः। प्रजातन्तुः अतीव मुख्यः। ब्रह्मचारी आश्रम गुरुकुलवास अनन्तरं तदनन्तरं गार्हस्थ्य स्वीकारः भवेत्। केवलं प्रजोत्पत्तिः प्रजातन्तु वृद्धिः न भवति। प्रजोत्पत्ति अनन्तरं स्वपुत्रादिकं स्वस्मिन्नेव धर्मे वर्धनमपि तत्र अतीव मुख्यं। तेनैव पितॄणां ऋणं समाप्यते। वेदसन्ततिरेव नः इत्येव प्रार्थनं भवति। एवं यः वैदिकधर्मः सनातनतया अस्माकं परम्परागतः भवति, तस्मिन्नेव धर्मे अस्माकं पुत्राः अपि आनेतव्याः, पुत्र्यश्च आनेतव्याः इति इत्यनेनैव पितृऋणस्य समाप्तिः भवति। प्रजातन्तुं मा व्यवच्छेत्सीः। यथा दशरथः स्वपुत्रान् वैदिकधर्मे एव प्रावर्तयत्, यथा कुन्ती माता कुन्ती पाण्डवान् वैदिकधर्मे एव प्रावर्तयत्, गुरुकुलवासं दत्त्वा वेदविद्यां दत्त्वा यथा पाण्डवान् अवर्धयत्, तथा अस्माकं यो धर्मः वर्तते, यानि वैदिक अनुष्ठानानि वर्तन्ते, तेषु अस्माकं पुत्रान् पुत्रीश्च
प्रवर्तयामः तदा एव पितृऋणं सम्पन्नं भवति। प्रजातन्तुं माप्यवच्छेत्सीः सत्यान्न प्रमदितव्यम्। सत्ये प्रमादं मा कुरु इत्यर्थः। सत्यात् न प्रमदितव्यम्। कृष्णस्य अंतर्धान अनन्तरम् अर्जुनः अत्यन्त दुःखितो भूत्वा क्लेशितश्च युधिष्ठिरं प्रति आगच्छति। अर्जुनं दृष्ट्वा युधिष्ठिरः तत्र पृच्छति किमर्थमयं क्लेशः। युधिष्ठिरः न जानाति, कृष्णस्य अंतर्धानं न जानाति। अर्जुनं प्रति पृच्छति, अरे अर्जुन धर्मात्मन् किमर्थमयं क्लेशः, किमर्थम् अतीव दुःखितः त्वम्, अस्य कारणं किम्? प्रश्नं पृच्छति युधिष्ठिरः, भवता प्रतिज्ञाभङ्गः कृतो वा, तस्मादेव भवतः मुखं म्लानं वा, अथवा शरणागतं न रक्षितवान् वा भवान्, तस्मादेव भवतः मुखे ग्लानिः भवति वा, भवतः मुखं म्लानं वा इति युधिष्ठिरः पृच्छति। अनेन किं ज्ञायते? शरणागत अरक्षणेन प्रतिज्ञाभङ्गेन वा कृष्णान्तर्धान समय दुःखम् अर्जुनः अनुभविष्यति इति ज्ञायते अनेन प्रश्नेन। तादृशाः अस्माकं नायकाः, महाभारतनायकाः वा रामायणनायकाः वा कदापि ते प्रतिज्ञां न त्यजन्ति, कदापि शरणागतं ते न त्यजन्ति। सत्यान्न प्रमदितव्यं, धर्मान्न प्रमदितव्यं, सदा धर्मे भवामः, धर्मेऽपि प्रमादं मा कुरु इति आचार्यस्य अनुशासनम्। धर्मस्य बहूनि विवरणानि सन्ति। अत्र एकं विवरणं दातुमिच्छामि। वयं सर्वे जानीमः इदं सूत्रं, यतः अभ्युदय निःश्रेयस सिद्धिः स धर्मः। अभ्युदयं नाम लोकक्षेमः, निःश्रेयसं तु आत्मशान्तिः। तयोरेव धर्म इति नाम। कुशलान्न प्रमदितव्यं, भूत्यै न प्रमदितव्यं। कुशलं नाम कौशलं, सामर्थ्यम्। अभ्युदयरूपधर्ममेव कुशलम् इति आचार्यः वदति। मम दृष्टिकोणम् एवं भवति, एवमेव पश्यामि अत्र। भूतिः नाम माङ्गल्यम्, आत्मशान्तिः भूतिः, लोकक्षेमः कौशलं। कुशलान् न प्रमदितव्यं, भूत्यै न प्रमदितव्यम् इति अत्र अभ्युदये निःश्रेयस धर्मौ आचार्यः उपदिशति इति मम चिन्तनम्। देवपितृकार्याभ्यां न प्रमदितव्यं। मातृदेवो भव, पितृदेवो भव। माता एव देवता। मातरं देवतारूपेण पश्यामः, यथा रामचन्द्रः पश्यति। सर्वं राज्यं त्यक्त्वा गङ्गातीरे अस्ति रामः, विविक्ते स्थाने लक्ष्मणेन सह। जनान् सर्वान् समाधाय तस्मिन् समये न अरुदत् रामः, किन्तु एकान्तस्थाने गङ्गातीरे प्रथमतया प्रलपति। किं प्रलपति? अरे राज्यं त्यक्तवान्, इदानीं दुःखितोऽस्मि, वने अस्मि इति न प्रलापः। किन्तु प्रलापः एवं भवति, मातरं विहाय अहम् आगतवान्, कथं माता भवेत्, मातृसेवां कः करोति, अम्बा कौसल्या कथं भवेत्, अम्बा सुमित्रा कथं भवेत्। हे लक्ष्मण, त्वं गच्छ अयोध्यां प्रति, मास्म मत्कारणात् देवी सुमित्रा दुःखमावसेत् इति वदति।
गच्छ अयोध्याम् इति लक्ष्मणं प्रति वदति मातृसेवार्थं गच्छ इति। एतादृशे मातृभक्तिः रामस्य केवलं कौसल्यायां न सुमित्रायां न कैकेय्यामपि एतादृश मातृभक्तिः भवति। चित्रकूटे यदा भरतं पश्यति पादुका प्रदान अनन्तरं भरतं प्रति वदति भरत मातरं रक्ष कैकेयीं मा रोषं कुरुतां प्रति मया च सीतया चैव सप्तोऽसि रघुनन्दन इति वदति। इयमेव रामस्य मातृभक्तिः। मातृदेवो भव पितृदेवो भव। राघवस्य पितृभक्तिरपि दृष्टा रामायणे। अहोधिक् नार्हसे देवी वक्तुं मां ईदृशं वचः अहं हि वचनात् राज्ञः पतेयम् अपि पावके भक्षयेयं विषं तीक्ष्णं मज्जेयम् अपि चार्णवे नियुक्तो गुरुणा पित्रा नृपेण च हितेन च। पितृनियुक्तः सन् विषमपि भक्षयेयं समुद्रेऽपि मज्जेयम् इति रामः वदति। पितृदेवो भव आचार्यदेवो भव। आचार्यविषये रामस्य भक्तिः। कश्चिदागत्य रामं वदति वसिष्ठः आगच्छन्नस्ति भवतः गृहम्। आगच्छति वा आगच्छतु आगच्छतु इति न वदति रामः। तच्छ्रवणेनैव कम्पः जायते तस्य शरीरे। रामचन्द्रः गृहं त्यक्त्वा धावति महर्षिं वसिष्ठं स्वागतं कर्तुं। तत्र गत्वा वसिष्ठ स्वागतमत्र वर्ण्यते। त्वरन्निव ससम्भ्रमः मानयिष्यन् स मानार्हं निश्चक्राम निवेशनात् अभ्येत्य त्वरमाणश्च रथाभ्यासं मनीषिणः ततः अवतारयामास परिगृह्य रथात् स्वयम्। एतादृशी भगवति वसिष्ठे रामस्य भक्तिः। आचार्यदेवो भव अतिथिदेवो भव। अतिथिः कश्चित् आगच्छति चेत् अतिथिपूजा कर्तव्या रन्तिदेववत्। विष्णुपुराणे भागवते रन्तिदेवस्य कथा आगच्छति। राज्यं सर्वं दारिद्र्येण पीडितं रन्तिदेवस्य। वृष्टिः नास्ति, सर्वे जनाः कष्टे पतन्ति। तस्मिन् समये किञ्चित् भोक्तुम् आरब्धवान् राजा। भोजनकाले तत्र केचन आगताः, त्रयः मनुष्याः आगताः। ते पृच्छन्ति अस्माकम् अपि भोजनम् आवश्यकं, बुभुक्षा वर्तते। रन्तिदेवः तत्सर्वं भोजनं तेभ्यः निवेद्य किमपि तस्मै न अवशिष्टम् अभवत्। तादृशं दानं रन्तिदेवस्य दृष्ट्वा ये तत्र आगताः ते स्वरूपं प्रादर्शयन्। ते ब्रह्मविष्णु महेश्वराः। ते आगत्य रन्तिदेवम् अपृच्छन् कस्य वरस्य अपेक्षा भवतः अस्ति इति। तदा रन्तिदेवः इदमेव वरं प्रार्थितवान्। कुत्रापि राज्ये कष्टं मा भवतु, सर्वे भवन्तु सुखिनः इति प्रार्थितवान्। अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि दोषरहितानि कर्माणि अनुष्ठातव्यानि अन्यानि मा कुरु। दोषसहितं वा दोषरहितं वा इति कथं ज्ञातुं शक्यते? यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि शिष्टाचारप्रमाणेन ज्ञातुं शक्यते। आचार्यपुरुषान् दृष्ट्वा तानेव उदाहरणरूपेण तानेव आदर्शरूपेण गृहीत्वा तेषां कर्माणि अनुसर इति आज्ञा। धर्मस्य बहूनि प्रमाणानि वर्तन्ते। श्रुतिः प्रमाणं, स्मृतयश्च प्रमाणम्, अंतरात्मा प्रमाणम्, एवमेव शिष्टाचारः प्रमाणं भवति। शिष्टाचारप्रामाण्यमस्ति धर्मस्य। केचन वदन्ति विधिवाक्यमेव प्रमाणं
धर्मस्य इति केचन वदन्ति, किन्तु शिष्टाचारप्रमाणम् आपस्तम्भः वदति न धर्माधर्मौ चरतः आवां स्व इति, न देवाः न गन्धर्वाः न पितरः इति आचक्षते अयं धर्मः अयम् अधर्म इति। धर्मो नाम कः, कथं धर्मस्य अनुष्ठानं भवति इति प्रश्नस्य उत्तरं ददाति महर्षिः आपस्तम्भः। धर्मो वा अधर्मो वा अस्मान् आगत्य न वदतः अहमेव धर्मः अहमेव अधर्मः इति। न देवाः वदन्ति न गन्धर्वाः वदन्ति, आकाशात् न पतति को धर्मः इत्यस्य उत्तरं न पितरः वदन्ति। आपस्तम्भः न धर्माधर्मौ चरतः आवां स्व इति, न देवाः न गन्धर्वाः न पितरः इत्याचक्षते अयं धर्मः अयम् अधर्म इति। किन्तु कथं धर्मः ज्ञायते? आपस्तम्भः वदति यस्तु आर्याः क्रियमाणं प्रशंसन्ति स धर्मः, यद्गर्हन्ते सः अधर्म इति। पूज्याः शिष्टाः ते यत् कुर्वन्ति क्रियमाणं कर्म यत् प्रशंसन्ति तस्य कर्मणः धर्म इति नाम। तत्र किमस्ति? शिष्टाचारप्रमाणमस्ति। विधिवाक्यमेव प्रमाणम्, अन्यत् सर्वम् अप्रमाणम् इति केचन। तस्मात् इतिहासपुराणानि धर्मस्य न प्रमाणानि इति केचन प्रौढिवादिनः वदन्ति। किन्तु शिष्टाचारः धर्मस्य प्रमाणं भवति चेत् अत्र रामायणं वा महाभारतं वा धर्मस्य प्रमाणं भवति। महाजनः येन गतः स पन्थः इति। अत्र पूर्वपक्षस्तु दयानन्देन स्थापितः पूर्वपक्षः अयं दयानन्दस्वामिभिः सत्यार्थप्रकाशे। ते वदन्ति ते मनुष्याणाम् आचार्याणां वा पूजनं निराकुर्वन्ति। सत्यार्थप्रकाशे ते वदन्ति पूजा कृता चेत् तेषां दोषोऽपि अस्मासु आगच्छति। तस्मात् केवल ईश्वरस्यैव पूजा कर्तव्या, मनुष्याणां पूजा न कर्तव्या। अवतार इति स्मृत्वा रामस्य वा कृष्णस्य वा पूजा न कर्तव्या। रामः उत्तम एव, उत्तममनुष्यः, किन्तु तस्य पूजनेन एवं रामे दोषाः भवेयुः, युधिष्ठिरेऽपि दोषाः भवेयुः। युधिष्ठिरः द्यूतक्रीडां कृतवान्, सा क्रीडा तु वेदविरोधिनी। अक्षैर्मा दिव्यः इति वेदस्य विधिवाक्यं, तत् विरुध्य द्यूतक्रीडा कृता युधिष्ठिरेण। तस्मात् युधिष्ठिरं पूजयामश्चेत् युधिष्ठिरस्य द्यूतक्रीडात्मकगुणः अपि अस्माकम् आगमिष्यति इति पूर्वपक्षः इति दयानन्दस्वामिभिः महद्भिः दयानन्दस्वामिभिः उच्यते तत्र सत्यार्थप्रकाशे। किन्तु अत्र पश्यामः चेत् अत्र श्रुतौ यानि अस्माकं सुचरितानि तानि त्वयोपास्यानि। आचार्यैः यत् शोभनं कर्म क्रियते तदेव अनुसर्तव्यम्, अन्यत् त्याज्यम्। आचार्ये दोषः अस्ति चेत् अयं दोष एव, किन्तु त्याज्य इति मत्वा तत् त्यक्त्वा आचार्येभ्यः गुणाः गृहीतव्याः। तदर्थम् अस्माकं विवेकस्य उपयोगः अतीव मुख्यः। अंतरात्मा धर्मं दर्शयति, श्रुतिश्च धर्मं दर्शयति। श्रुतिमनुसृत्य अंतरात्मानमनुसृत्य आचार्याणां कर्माणि दृष्ट्वा तत्र यत् साधु भवति तदेव अस्माकं जीवने गृहीतव्यं। तदर्थं बुद्धिः उपयोक्तव्या इति अतीव मुख्यविषयः। यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि। आचार्यपूजा कर्तव्या, पूजया एव तेषां गुणाः अस्मासु आगच्छन्ति। किन्तु सूक्ष्मदृष्ट्या ये गुणाः तानेव दृष्ट्वा तानेव ते एव गृहीतव्याः। ये दोषाः सन्ति ते त्याज्याः, ते हेयाः इति। यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि इति
एतत् सर्वं कथं श्रुतौ धर्माः सन्ति, ते धर्माः कथम् अस्माभिः अस्माकं जीवने गृहीतव्याः इति पश्यामश्चेत् एकवाक्यस्य इतिहासपुराणेषु उदाहरणानि भवन्ति। मातृदेवो भव इत्यत्र कथं पाण्डवानां कुन्त्यां भक्तिः अस्ति, रामचन्द्रस्य लक्ष्मणस्य वा मातरि कौसल्यायां वा सुमित्रायां वा भक्तिरस्ति इत्यादिकं सर्वं द्रष्टुं शक्यते। इदानीं यः अवकाशः लभ्यते तस्मिन् समये इदं प्रकरणमेव द्रष्टुं शक्यते। वेदसारभूतवाक्यानि इमानि वेदमनुच्य आचार्यः अन्तेवासिनमनुशास्ति इति। तस्मात् इदं प्रकरणम् अस्मिन् प्रवचने गृहीतम्। अत्र वेदविज्ञानगुरुकुले आचार्याणां निकटे एतादृश प्रवचनं ममापि महद्भाग्यमिति विज्ञापयन् विरमामि। धन्यवादः। ते विषये यदि प्रश्नाः सन्ति आचार्याः मातृश्रियः च प्रष्टुं शक्नुवन्ति। रङ्गन्महोदयानां एतावत्पर्यन्तं यद् निरूपणं वर्तते तद्विषये यदि जिज्ञासा अस्ति तर्हि प्रष्टुं शक्नुवन्ति। विशिष्य रङ्गन्महोदयाः अत्र गुरुकुलत्रयस्यापि आचार्याः मातृश्रियः अत्र समवेताः वर्तन्ते। मैत्रीगुरुकुलस्य, प्रबोधिनीगुरुकुलस्य, वेदविज्ञानगुरुकुलस्य। महोदय नमस्ते। नमस्ते। हरि ओम्। नमस्ते महोदय, प्रसन्नाचार्य इति प्रबोधिनीगुरुकुलतः। वाल्मीकि रामायणविषयकः प्रश्नः श्रूयते खलु महोदय? श्रूयते श्रूयते। इदानीं तत्र उत्तरकाण्डं वाल्मीकिद्वारा विरचितं वा अथवा न वा इति प्रश्नः अस्ति। मम चिन्तनम् एवं वर्तते, उत्तरकाण्डं न वाल्मीकि विरचितमित्येव। बहु वाल्मीकि हृदय विरुद्धविषयाः बहवः सन्ति उत्तरकाण्डे। भाषाशैली अपि प्रायशः अन्या भवति इति कारणेन उत्तरकाण्डस्य प्रक्षिप्तत्वं मया विचारितं। मम पुस्तकेपि एवमेव लिखितं। श्रीमद् रामायण 10 वाल्यूम्स् पुस्तकमस्ति। तत्र विस्तृतरूपेण कथम् उत्तरकाण्डं प्रक्षिप्तम् इति विचारितं। कुतः तत् आगतम् इति किमपि तस्य निरूपणमस्ति वा महोदय? तदपि कुतः इति अहं न जानामि, केन लिखितम् इति, किन्तु कस्मिन् काले इति अनुमीयते। सेकेण्ड् सेञ्चुरी BC इति मया चिन्तितं। कारणं तु सेकेण्ड् सेञ्चुरी BC पूर्वं यत् ये ग्रन्थाः अभवन् तत्र कुत्रापि उत्तरकाण्डं नास्ति। महाभारते उत्तरकाण्डं नास्ति, उत्तरकाण्डकथा नास्ति। भासकाव्येपि उत्तरकाण्डकथा नास्ति, दशरथजातकेपि उत्तरकाण्डकथा नास्ति। तस्मात् सेकेण्ड् सेञ्चुरी BC अनन्तरं ये आगच्छन्ति कालिदासादयः, तेषु कविषु अपि तेषु कविषु एव न्यूनतया उत्तरकाण्डमस्ति। तत्रापि विस्तृतरूपेण अस्माभिः न दृश्यते। कम्बे वा तुलसीदासे वा उत्तरकाण्डमेव नास्ति। किन्तु माधवकन्दळि अस्सामी कविः तत्रापि नास्ति। भावार्थरामायणे अस्ति, एकनाथस्य भावार्थरामायणे, तदपि एकनाथेन लिखितम्, अन्येन केनचित् लिखितम् अस्ति। प्रायशः न्यूनतया एव उत्तरकाण्डमस्ति सेकेण्ड् सेञ्चुरी BC अनन्तरं। सेकेण्ड् सेञ्चुरी BC पूर्वम् उत्तरकाण्डकथा एव भारतदेशे नासीत् इति कारणेन सेकेण्ड् सेञ्चुरी BC एव उत्तरकाण्डस्य प्रारम्भः इति अनुमीयते। उत्तररामचरितम् इति उत्तररामचरितं फस्ट् सेञ्चुरी CE भवभूतेः। ये उत्तरकाण्डं लिखन्ति भवभूत्यादयः
ते सर्वे उत्तरकाण्डस्य समर्थनं कर्तुमेव लिखन्ति उत्तरकाण्डं बेटर् रूपेण दातुं शक्यते वा तया कथया अतृप्ताः कथं तस्याः कथायाः समर्थनं कुर्मः इत्येव लिखन्ति धन्यवादः हरि ओम् नमस्ते नमस्ते रामायणे अनेके प्रक्षेपांशाः सन्ति इति उच्यते इतोपि के ते प्रक्षेपांशाः सन्ति तत्र रामायणं मध्ये प्रक्षेपांशाः भवन्ति वा इति भवितुम् अर्हन्ति बहवः पाठाः सन्ति रामायणस्य तत्र सर्वेषां पाठानां यत् यत् सामान्यं नास्ति तत् प्रक्षिप्तम् इति अनुमातुं शक्यते तत् प्रक्षिप्तम् इति निर्णीतरूपेण वक्तुं न शक्यते अनुमातुं शक्यते क्रिटिकल् एडिशन् आफ् रामायण पश्यामः चेत् तत्र सर्वेषां रामायणपाठानां सामान्यतया यत् यत् नास्ति किं नास्ति सभायां सुमन्त्रः एकां कथां वदति कैकेय्याः मातृ विषये पिपीलिका भाषां शृणोति कैकेय्याः पिता सः हसति इति एका कथा आगच्छति सा कथा सामान्यतया सर्वेषु पाठेषु नास्ति तस्मात् स सर्गः प्रक्षिप्तो भवितुम् अर्हति इति अनुमानमेव एवम् आरण्यकाण्डे शूर्पणखा आगमनपूर्वं रावणसभां गत्वा कम्पनो नाम राक्षसः करदूषणवधं प्रति विज्ञापयति रावणं 31 सर्गः स सर्गः सर्वेषु पाठेषु नास्ति इति कारणेन सोऽपि प्रक्षिप्तो भवितुमर्हति इति अनुमानमेव एतादृश अनुमानानि भवितुमर्हन्ति लङ्कादहनविषये लङ्कायाः दुर्गाणि एव हनुमान् दहति लङ्कायाः गृहाणि यानि दहति इति श्लोकाः सन्ति ते श्लोकाः सर्वेषु पाठेषु सामान्यतया न सन्ति इति कारणेन प्रक्षिप्ताः भवितुमर्हन्ति इति अनुमानं तदेव वाल्मीकिना एव लिखितं खलु रामायणं निश्चयेन वाल्मीकिना तत्र प्रक्षेपांशाः भविष्यन्ति तत्र अत्यधिक दीर्घकालः अस्ति किल सर्वेषु ग्रन्थेषु तत्र एक्सेप्शन् वेद एव वेदं विना सर्वेषु ग्रन्थेषु सर्वत्र लोके परिवर्तनं वा प्रक्षिप्तांशाः वा भवितुम् अर्हन्ति तदेव लाजिकल् भवति सर्वेषु इतिहासपुराणेषु वा इतरग्रन्थेषु वा बौद्धशास्त्राणां वा जैनशास्त्र सर्वत्र प्रक्षेपाः वा अथवा परिवर्तनं वा किञ्चित् भवन्ति एव तत् पश्यामः सर्वत्र एवं रामायणेपि भवितुमर्हति इति एतत् सर्वम् अनुमानमेव निर्धारणतया अस्माभिः न वक्तुं शक्यते अयं सर्गः प्रक्षेपः प्रक्षिप्तः इति किन्तु सर्वेषु पाठेषु न साधारणमिति कारणेन एते सर्गाः प्रक्षिप्ताः भवेयुः इति अनुमीयते महोदय प्रसन्नाचार्य पुनः एकः प्रश्नः तत्र रामस्य वनवासकाले 13 वर्षाणि यावत् तत्र सीतापहरणम् इत्यादिकं सर्वम् अन्तिमवर्षे अभवत् इति तावति कालस्य कालं रामः वनवासे कथं व्याहृतवान् तस्य किमपि विवरणं लभ्यते कुत्रापि कथम् इति प्रश्नः कथम् उवास इति वा तत्र वनवासं कृतवान् सः वर्णनं कुत्रापि एकेनैव श्लोकेन संक्षिप्तरूपेण वाल्मीकिः वदति तस्याः कथायाः विस्तारः न अस्ति रामायणे अन्तिमसंवत्सरद्वयमेव 13 संवत्सरे तथा 14 संवत्सरे का कथा अस्ति इत्येव वाल्मीकेः गोल् वाल्मीकेः
लक्ष्यभूतविषयः रामकथया कथं धर्मः दर्शितव्यः इति तदर्थं सः कांश्चन घट्टानेव पिक् कृतवान् स्वीकृतवान् तानेव घट्टान् वर्णयति रामस्य वनवासप्रारम्भः तदनन्तरं भरतागमनं तदनन्तरं सीतापहरणम् एतैः घट्टैः धर्मः दर्शयितुं शक्यते इति महर्षि वाल्मीकिः चिन्तितवान् तानेव घट्टान् दर्शयति तानेव सर्वेपि अनुसरन्ति तुलसीदासः कम्बः सर्वे तानेव घट्टान् लिखन्ति पूर्णतया रामस्य जीवनं लेखितव्यम् इति वाल्मीकेः सङ्कल्पः अभवत् वा इत्येव अस्माकं शङ्का अस्ति तस्मादेव काव्यम् इति वदामः रामायणं काव्यस्य काव्ये तु काव्यं नाम बयोग्रफी नास्ति तत्र एकं थीम् वर्तते तत् तेन थीमेन थीम् इति संस्कृते किम् तत्र एकः उद्देशः वर्तते तम् उद्देशं पूरयितुमेव पूर्णतया काव्यं भवति अहं रघु आचार्यः इति वेदविज्ञानगुरुकुले अस्मि। नमस्ते। मम प्रश्नः अस्ति अग्रे किञ्चित् संशोधनं वा किमपि कर्तव्यं चेत् रामायणं महाभारतम् आधारीकृत्य कथं कर्तुं शक्यते जीवनं प्रति नाम अप्लै कर्तव्यं चेत् कथं कर्तुं शक्यते इत्यस्मिन् कथं नाम कस्मिन् विश्वविद्यालये वा अथवा कस्मिन् शीर्षके वा न इदानीं किञ्चित् संशोधनं कर्तव्यम् इत्युक्ते इदानीं बहवः रामायणादिकम् आधारीकृत्य आक्षेपादिकं कुर्वन्ति इदानीम् अन्ते केचन शूद्रस्य वधां कृतवान् इत्यादिकम् आधारीकृत्य आक्षेपान् कुर्वन्ति अतः अस्माभिः किञ्चित् संशोधनं वा अथवा अध्ययनं वा कर्तव्यं चेत् कया दृष्ट्या कर्तव्यम् कथं तेभ्यः उत्तरं दातव्यम् इति वा आमामाम् एकस्मिन् विषये उत्तरं दातव्यं चेत् कर्तव्यं तदर्थं मूलग्रन्थः पठितव्यः तदनु ये एवं खण्डनं कुर्वन्ति तेषां ग्रन्थेपि परिचयः भवतु केचन सन्ति इदानीमपि केचन सन्ति देवदत्त पट्नायक एवं एते सर्वे पूर्वपक्षस्थाने भवन्ति अस्माकं शेल्डन् पोलाक् इत्यादीनां पुस्तकेषु रामायणखण्डनमस्ति यो यत् यत् खण्डनम् अस्ति इति ज्ञात्वा तदनन्तरं तदर्थम् उत्तरं दातुं मूलतया मूलरामायणमेव पठितव्यं तदर्थं मूलरामायणं पठित्वा तत् मनसि गृहीत्वा उत्तरं दातुं शक्यते मयापि किञ्चित् कृतं तत्र 10 वाल्यूम् रामायणम् इति पुस्तकम् अवदं किल तत्र अन्तिमभागेषु अन्तिमचतुर्भागेषु बहुधा विचारितम् इदानीं यद्रूपेण खण्डनमस्ति तत् कथं समर्थितुं शक्यते इति विस्तृतरूपेण केषाञ्चित् वादः तत् एके रामानुजन् इति अस्ति तेषां वादाः खण्डिताः एतादृशपुस्तकं वादप्रतिवादरूपकपुस्तकं पठित्वा तदनन्तरं तैः यत् न कृतं यादृशं खण्डनं न कृतं तत् मनसि कृत्वा लेखितुं शक्यते आचार्य उदाहरणमेकं वदन्ति वा किञ्चित् उदाहरणं भवता उक्तमेव उदाहरणं रामः शूद्रं जगाने शम्भूकः इति तस्य नाम शम्भूकः तपश्चचार इति एकेन कारणेन रामः शम्भूकम् अवदीत् इत्येव अस्ति अन्ये अनन्तरं केचन ग्रन्थाः आगताः तत्र शम्भूकविषये केचित् अन्ये दोषाः अपि आरोपिताः शूद्रः अयोध्या बालकान् जगान तत्कारणेन
शम्भूकस्य वधः आवश्यकः आसीत् इति कल्पना अस्ति, किन्तु उत्तररामायणे तु सः तपश्चचार इति कारणेनैव रामः अवदीत् इति आगच्छति। तत्र उत्तरम् एतदेव, उत्तररामायणं तु वाल्मीकिना न कृतम्, उत्तररामायणं मूलरामायणं नास्ति इत्येतदेव उत्तरं तदर्थम्। उत्तररामायणं कथं वाल्मीकिना न कृतम् इति सम्यक् ज्ञातव्यं तदेव। प्रायशः बहु प्रश्नाः रामायणविषये, बहु खण्डनानि सर्वाणि उत्तररामायणस्थान्येव। पश्यामः अत्र आरण्यकाण्डे शबरीं दृष्ट्वा कथं तपश्चरति शबरी इति, तत्र कच्चिते निर्जिता विघ्नाः, कच्चिते वर्धते तपः, कच्चिते नियतः क्रोध आहारश्च तपोदने इत्यादिकं पृच्छति रामः। शबर्याः तपसा तुष्यति रामः। तादृशो रामः एकशूद्रः तपश्चर्यां करोति इति एकेनैव कारणेन कैपिटल पनिष्मेंट ददाति वा इति कथाविरोधः वर्तते मूलरामायणस्य। शबरी तु कथं वक्तुं शक्यते, चातुर्वर्ण्ये नास्ति शबरी। तादृशीं नारीं प्रोत्साहयति रामः तपस्यायां। कथं स रामः शम्भूकं तत्र जगाने इति प्रश्नः अस्ति एव। कथाविरोधः वर्तते इति कारणेन अत्र उत्तररामायणं वाल्मीकिना न कृतम् इति। इदमेव उदाहरणं। समयः व्यतीतः, संक्षेपतः उत्तरं ज्ञातुम् इच्छामि। रामायणमहाभारतग्रन्थयोः इतिहासग्रन्थत्वेनापि परिगणनं वर्तते। केचन एतौ इतिहासग्रन्थौ इति वदन्ति, केचन इदानीं यथा भवद्भिरुक्तं तथा तस्य काव्यमो इति वा तत् पुराणम् इति वा परिगणयन्ति। भवतां तस्य विषये कः आशयः? रामायणं काव्यमपि इतिहासरूपेणापि वर्तते। उभयमपि वाल्मीकिना उक्तं, तस्मादेव तस्य आदिकविः इति नाम, रामायणस्य आदिकाव्यम् इति नाम। वाल्मीकिरेव इतिहासम् इत्यपि वदति, काव्यम् इत्यपि, काव्यरूप इतिहासोऽयं रामायणम् इति। लोकं वदन्ति तस्य लोके श्लोकः कः? श्लोकः काव्यं रामायणं कृष्णं सीतायाश्चरितं महत् इति आगच्छति। एवं इममार्षं स्तवं दिव्यम् इतिहासं पुरातनम् इत्यपि आगच्छति। तस्मात् रामायणस्य उभयत्वं तत् महात्म्य भागे वर्तते न मूले रामायणे एव काव्यशब्दोऽपि प्रयुक्तः, इतिहासशब्दोऽपि प्रयुक्तः रामायणस्य, किन्तु पुराणशब्दः नास्ति। रामायणस्य पुराणत्वं नास्ति, काव्यत्वम् इतिहासत्वम् उभयमपि वर्तते। अस्तु, धन्यवादाः। एतावत्पर्यन्तं प्रोफेसर् रङ्गन् महोदयेन दृष्टान्तपुरस्सरम् इतिहासपुराणाभ्यां वेदं समुपब्रह्मयेत् इति विषयमाश्रित्य सम्यक् यथा सर्वेषां प्रत्यायनं स्यात्, वेदस्य रामायणादीनां च अध्ययने यथा प्रवृत्तिः स्यात् स्वधर्माचरणदृष्ट्या, तथा तैः सम्यक् उपपादनं कृतं। सर्वे वयं तैः सम्प्रेरिताः। अग्रेपि वयं तेषां वचः, अनुभवं, ज्ञानं च श्रोतुं ज्ञातुं च इच्छामः। सर्वेषां गुरुकुलपरिवारीयाणां परतः हार्दाः धन्यवादाः भवेयुः। धन्यवादाः। विशिष्य रामचन्द्राचार्याः अपि अत्र भवतां अवधौ वर्तन्ते। अन्ये च गुरुकुलत्रयस्य आचार्याः प्राचार्याश्च वर्तन्ते। धन्यवादाः। आपराह्निकसत्रं 3 आरप्स्यते। राष्ट्रीय स्वयंसेवक संघस्य दृष्ट्या यः गुरुकुलानां समालोचकः पट्टाभिरामः, सः अवधिं स्वीकरोति। वयं सर्वेपि एक्साक्ट् 3 समवेताः भवेम। ततः निमेषद्वयात् प्राक् नमो नमः।
Recording stopped.